श्रीदुर्गा नीराजनपञ्चकं कर्पूरेण वरेण पावकशिखा शाकायते तेजसा वासस्तेन सुकम्पते प्रतिपलं ज्ञानं मुहुर्मोदते नेत्राह्लादकरं सुपात्रलसितं सर्वाङ्गशोभाकरं दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनम् आदौ देवि ददे चतुस्तव पदे त्वं ज्योतिषा भाससे दुष्टैतन् मम मानसे बहुविधा स्वाशा जरीजृम्भते प्रारब्धानि कृतानि यानि नितरां पापानि मे नाशय दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनं नाभो द्विः प्रददे नगे शतनये त्वद्भा बहुभ्राजते तेन प्रीतमना नमामि सुतरां याचेऽपि मे कामनं शान्तिर्भूति ततिर्विभातु सदने निशेषसौख्यं सदा दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनम् आस्यैतेऽपि सकृद्ददे द्युतिधरे चन्द्राननं दीप्यते दृष्टा मे हृदये विराजति महाभक्तिदयासागरे नत्वा त्वच्चरणौ रणाङ्गनमनः शक्तिं सुखं कामये दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनं मातो मङ्गलसाधिके शुभतनौ ते सप्तकृत्वो ददे तस्मात्तेन मुहुर्जगद्वितकरं सञ्जायते सन्महः त्वद्भासा विपदः प्रयान्तु दुरितं दुःखानि सर्वाणि मे दुर्गे प्रीतमना भव तव कृते कुर्वे सुनीराजनम् इति श्रीव्रजकिशोरः त्रिपाठी विरचितं श्रीदुर्गा नीराजनपञ्चकं सम्पूर्णम्।